जय श्रीमन्नारायण। उत्तर अमेरिकायाम् अर्कन्सा नगरे बेण्टन्विल् क्षेत्रे स्थित श्रीरामानुजदास श्रीमन् वेणुगोपालमहोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। पञ्चदशोऽध्यायः पुरुषोत्तमप्राप्तियोगः। प्रथमः श्लोकः। ऊर्ध्वमूलम् अधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। ओम। गीताचार्यः श्रीकृष्ण परमात्मा अर्जुन समेतम् अस्मान् सर्वान् पुरुषोत्तमप्राप्तियोगं शिक्षयति। परमात्मा वदति, अर्जुन, सदा नित्यम् अव्ययं च भवति अश्वत्थवृक्षः। एतस्य वृक्षस्य ऊर्ध्वमूलम् अधः शाखं भवति, तथा छन्दांसि एतस्य वृक्षस्य पर्णानि भवन्ति। एतस्य अश्वत्थवृक्षस्य रहस्यं यः जानाति सः वेदवित् भवति। अर्जुन, जननमरणचक्रं यत् भवति तत् अश्वत्थवृक्षमिव भवति। यथा अस्य वृक्षस्य मूलानि ऊर्ध्वं भवन्ति तथैव चतुर्मुखब्रह्म ऊर्ध्वलोके भवति। यथा अस्य वृक्षस्य शाखानि अधः प्रसरन्ति तथैव देवताः, मनुष्याः, पशवः सर्वे अधोलोके भवन्ति। एषः वृक्षः कदापि शुष्कः न भवति, अतः एषः नित्यं सनातनं च भवति इति उक्तम्। अस्य वृक्षस्य पर्णानि छन्दांसि भवन्ति। वेदमन्त्रोक्तानि कर्माणि अस्य वृक्षस्य पर्णानि भवन्ति। कर्मफलानि प्राप्तुं कृतकर्माणि अस्य वृक्षस्य वृद्धिकारणं भवति। अयं निजः रहस्यं वा यः जानाति सः वेदवित् भवति अर्जुन। एवं श्रीकृष्ण परमात्मा अत्र अश्वत्थवृक्षं जननमरणचक्रेण तुलनां करोति। अपि च सः वेदानां महत्त्वं बोधयति, तथा तेषाम् अवगमनम् एवं तेषु श्रद्धा च भवितव्या इति वर्णयति। अश्वत्थवृक्षस्य द्वारा वेदान्तर्गतं ज्ञानं बोधयति। अतः वयं सर्वे अस्मात् जननमरणचक्रात् उत संसारात् यत्र अश्वत्थवृक्षे इव परिश्लिष्टाः स्मः तस्मात् बन्धनात् विमुक्ताः भवन्तः श्रीमन्नारायणं प्राप्तुं प्रयत्नं कुर्मः। श्रीकृष्णपरमात्मनः उपदेशान् ध्यायन्तः अस्माकं जीवनं सार्थकं कर्तुं श्रीमन्नारायणे शरणागतिं कर्तुं प्रयत्नं कुर्वन्तः वयं सर्वे श्रीकृष्णपरमात्मनः वचनानि अनुसरामः। ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। श्रीमद्भगवद्गीतायाः सारांशः, अष्टप्रतिज्ञाः च। श्रीकृष्णपरमात्मना भगवद्गीतायाः 18 अध्याये 65 श्लोकात् 70 श्लोकेषु 8 विषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, एतेषाम् 8 विषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति। श्रीकृष्णपरमात्मनः
सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत् करिष्ये वचनं तव इत्युक्ते हे कृष्ण, भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविधसाफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् अष्टविषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया अन्यपूजा तपः यज्ञः किमपि नास्ति एव। एताः अष्टप्रतिज्ञाः स्वमनसि हृदये च धारयन्तु। एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं वयं पश्येम। इदानीम् अस्माकम् अष्टप्रतिज्ञाः। भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। भो श्रीमन्नारायण, यथा उपदिष्टं भवता अहं सदा भक्तो भवामि। भो श्रीमन्नारायण, भवान् यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि। बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि। मामेकं शरणं व्रज। भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं मा शुच। अहं कदापि न दुःखो भवामि। भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुगृहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये। यथा भवतः इच्छा तथैव आचरणं करिष्ये। भवतः एव सेवां करिष्ये। यदि एवं श्रीमन्नारायणस्य वचनं पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन पुनः प्रतिज्ञां कुर्मः। भो श्रीमन्नारायण, करिष्ये वचनं तव। ऊर्ध्वमूलम् अधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। ॐ ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्।